सर्वेभ्यो नमस्कारः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते। 41तमः श्लोकः। तवाधारे मूले सह समयया लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननीमज्जगदितम्। पदच्छेदः। तव आधारे मूले सह समयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्याम् एताभ्याम् उदयविधिम् उद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननीमत् जगत् इदम्। अन्वयः। हे भगवति, तव मूले आधारे लास्यपरया समयया सह नवरसमहाताण्डवनटं नवात्मानं मन्ये उदयविधिम् उद्दिश्य दयया सनाथाभ्याम् एताभ्याम् उभाभ्याम् इदं जगत् जनकजननीमत् जज्ञे। आनन्दलहरी इति प्रथमभागस्य अन्तिमः श्लोकः। अन्तिमेन श्लोकेन षष्ठचक्रस्थं मूलाधारस्थितं पार्वतीसहितं श्रीमहादेवं स्तौति। मूलाधार चक्राधिष्ठानदेवते समयाम्बा महानटेश्वरो स्तुवन् तयोः एव अनुकूलयोः जगदुत्पत्तिहेतुत्वं प्रतिपादयति। महानटेश्वरः लास्येश्वरी च पूज्यौ। हे भगवति, तव मूले आधारे लास्यपरया समयया सह नवरसमहाताण्डवनटं नवात्मानं मन्ये। तव भवत्याः मूले आधारे मूलाधारचक्रे इत्यर्थः। आधारे आधारचक्रे चतुर्दलपद्ममध्ये लास्यपरया समयया लास्ये नृत्ये परं तात्पर्यं यस्याः तया स्त्रीकर्तृकं नृत्यं लास्यमिति उच्यते। शृङ्गारप्रधानं नृत्यं नृत्तासक्तया तया लास्यतत्परया लास्यप्रियया समयया सह समयसंज्ञया समं याति प्राप्नोति इति समया। पञ्चविधं साम्यं शक्तिसम्प्रदाये उच्यते। अधिष्ठान अनुष्ठान अवस्थान रूप नाम साम्यम्। एतैः शिवसादृश्यं याति समया देवी। शिवेन सह साम्यं याति समयया सह साकं समयाख्यया शक्त्या सह नवरस महाताण्डवनटं नवभिः शृङ्गारादिभिः रसैः महत् अद्भुतं ताण्डवं तत्र नटम् अभिनेतारं पुंकर्तृकं नृत्यं ताण्डवमिति उच्यते। नव च ते रसाः नवरसाः ते विद्यन्ते यस्मिन् रस्यते आस्वाद्यते इति रसः। नवरसपूर्ण महाताण्डवनृत्तं कुर्वन्तम् आनन्दभैरवं नवात्मानं नवव्यूहात्मकम् आनन्दभैरवं तवात्मानं मन्ये भगवति नवात्मानमनघम् इति 34तमे श्लोके नवात्मानविषये वयं ज्ञातवन्तः। षट्चक्राणि ग्रन्थित्रयं च मिलित्वा नव
तानि स्वरूपं यस्य तं नवात्मानम् इति वा तादृशं शिवम् अहं मन्ये, अहं जानामि, अहं ध्यायामि। उदयविधिम् उद्दिश्य एताभ्याम् उभाभ्यां दयया सनाथाभ्याम् इदं जगत् जनकजननीमत् जज्ञे। उदयविधिम् उद्दिश्य, उदयविधिम् उत्पत्तिम् उद्दिश्य महासंहारानन्तरं जगतः उत्पत्तिम् अनुसन्धाय पुनरुज्जीवनाय सृष्टिप्रक्रियाम् उद्दिश्य दयया कृपया नष्टस्य विश्वस्य कल्याणाय परमकारुणिकत्वेन दग्धलोकस्य पुनरुत्पादननिमित्तम् एताभ्याम् उभाभ्याम् आनन्दभैरवी महाभैरवाभ्यां भवानी शङ्कराभ्यां लास्यताण्डव समुत्सुकाभ्यां देवदेवीभ्यां सनाथाभ्यां मिलिताभ्यां नाथेन सह वर्तेते ताभ्यां सहकृताभ्यां दयया युक्ताभ्यां किमर्थम् उदयविधिम् उद्दिश्य ताभ्याम् इदं पूर्वोक्तं जगत् प्रपञ्चः स्थावर जङ्गमात्मकं भुवनं सिसृक्षोन्मीलित अनुग्रहेण जगत् इदं जनक जननीमत् माता पितृमत् माता पितृयुक्तं जज्ञे उत्पन्नम् उत्पेदे जगत् जनक जननीमत् जातं जगतः जननी अस्ति जनकः अस्ति इति भावः। जज्ञे इत्यत्र लिट्लकारः जनी प्रादुर्भावे इत्यस्मात् धातोः आत्मनेपदे प्रथमपुरुष एकवचनं। जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति प्रसिद्धं किल। तयोः पार्वती परमेश्वरयोः अनुग्रहेण इदं जगत् यथापूर्वम् उत्पन्नं भवति। तव मूले आधारे लास्यपरया समयया सह नवरसमहाताण्डवनटं नवात्मानम् अहं मन्ये। उदयविधिम् उद्दिश्य दयया सनाथाभ्याम् एताभ्याम् उभाभ्याम् इदं जगत् जनक जननीमत् जातम्। श्लोकषट्के भगवत्पादैः आधारकमलादिक्रमं विहाय आज्ञाचक्रादिक्रमेण अवरोहणक्रमेण पूजाप्रकारः कथितः। अयमाशयः आत्मन आकाशसम्भूतः आकाशाद् वायुः वायोरग्निः अग्नेरापः अद्भ्यः पृथिवी इति श्रौतक्रममवलम्ब्य अवरोहणक्रमेण उक्तः इति आचार्याः सूचयन्ति। आनन्दलहरी इति प्रथमभागे शिवशक्तितत्त्वाधिष्ठितवर्णनानि कुण्डलिनी उपासना तान्त्रिक यान्त्रिक ध्यानप्रकाराः च प्रतिपादिताः इति वयं ज्ञातवन्तः। अग्रिमश्लोकादारभ्य देव्याः सौन्दर्यस्य अद्भुतं वर्णनमस्ति। पुनः श्लोकं पठामः। तवाधारे मूले सह समयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननीमज्जगदिदम् इति सौन्दर्यलहर्याम् आनन्दलहर्याख्यः प्रथमभागः। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः।
हरिः ओम्। धन्यवादः।